अथ द्वितीयः सर्गः ब्रह्मागमनं नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिः यथावत् पूजितस्तेन देवर्षिर्नारदस्तदा आपृच्छैवाभ्यनुज्ञातः स जगामाविहाय समुहूर्तं गते तस्मिन् देवलोकं मुनिस्तदा जगामा तमसा तीरं जाह्नव्यास्त्वाविदूरतः स तु तीरं समासाद्य तमसाया महामुनिः शिष्यमाहास्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम् अकर्दाममिदं तीर्थं भरद्वाजनिशामय रमणीयं प्रसन्नाम्बोसन्मनुष्यमनो यथा नश्यतां कलशस्ताता दीयतां वल्कलं मम इदमेवावगाहिष्ये तमसा तीर्थमुत्तमम् एवमुक्तो भरद्वाजो वाल्मीकेन महात्मना प्रायच्छत मुनेस्तस्या वल्कलं नियतो गुरोः स शिष्या हस्तादादाय वल्कलं नियतेन्द्रियः विचचारा च पश्यंस्तत् सर्वतो विपुलं वनं तस्याभ्यासे तु मिथुनं चरन्तामनपायिनं ददर्श भगवांस्तत्राक्रौञ्चयोश्चारुनिस्वनं तस्मात्तो मिथुनादेकं पुमांसं पापनिश्चयः जघाना वैरनिलयो निषादस्तस्य पश्यतः तं चोणितपरीताङ्गं चेष्टमानं महीतले भार्या तु निहतं दृष्ट्वा रुरावा करुणां गिरं विमुक्ता पतिना तेन द्विजेन सहचारिणा ताम्राशीर्षेण मत्तेन पत्रिणा चाहितेन वै तथाविधं द्विजं दृष्ट्वा निषादेन निपातितं ऋषेर्धर्मात्मनस्तस्या कारुण्यं समपद्यत ततः करुणवेदित्वा दधर्मोऽयमिति द्विजः निशाम्या रुदतीं क्रौञ्चम् इदं वचनमब्रवीत् मा निषादा प्रतिष्ठां त्वम् आगमः शाश्वती समाह यत्क्रौञ्चा मिथुनादेकम् अवधि काममोहितं तस्यैवं ब्रुवतश्चिन्तां बभूवा हृदि वीक्षतः शोकार्तेनास्य शकुनेः किमिदं व्याहृतं मया चिन्तयन् सा महाप्राज्ञश्चकारामतिं शिष्यं चैवाब्रवीद्वाक्यम् इदं सा मुनिपुङ्गवः पादबद्धोऽक्षरसमंस्त्रीलय समन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा शिष्यस्तु तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमं प्रतिजग्राह संहृष्टास्तस्य तुष्टोद्भवद्गुरुः सोऽभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथाविधि तमेवा चिन्तयन्नर्थम् उपावर्तत वै मुनिः भरद्वाजस्ततः शिष्यो विनीतः श्रुतवान् गुरोः कलशं पूर्णमादाय पृष्ठतोऽनुजगामः स प्रविश्याश्रमपदं शिष्येण सह धर्मवित् उपविष्टः कथाश्चान्यश्चकारा ध्यानमास्थितः आजगामा ततो ब्रह्मन् लोककर्ता स्वयं प्रभुः चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवं वाल्मीकिरथ तं दृष्ट्वा सहसोत्थाय वाग्यतः प्राञ्जलिः प्रणतो भूत्वा तस्थो परमविस्मितः पूजयामास तं देवं पादार्घ्यासनवन्दनैः प्रणम्य विधिवच्चैनं पृष्ट्वा चैवाप्यनामयम् अथोपविश्य भगवान् आसने परमार्चिते वाल्मीकये च ऋषये सन्धिदेशासनान्तता ब्रह्मणा समनुज्ञातः सोऽप्यपाविशदासने उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना यस्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात् शोचन्नेवामहुः क्रौञ्चीमुपश्लोकमिदं पुनः जगावन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहस्य मुनिपुङ्गव श्लोक एव त्वया बद्धो नात्राकार्या विचारण मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती रामस्य चरितं कृत्स्नं कुरु त्वां ऋषि सत्तम धर्मात्मनो गुणवतो लोके रामस्य धीमतः वृत्तं कथय वीरस्य यथा ते नारदच्छ्रुतं रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः रामस्य सह सौमित्रे राक्षसानां च सर्वशः वैदेह्याश्चैव यद्वृतं प्रकाशं यदि वा रहः यच्छाप्याविदितं सर्वं विदितं ते भविष्यति न ते वागनृता काव्ये कचिदत्र भविष्यति
कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामायणकथा लोकेषु प्रचरिष्यति यावद् रामायणकथा त्वत्कृता प्रचरिष्यति तावदूर्ध्वमधश्च त्वं मुल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरदीयतः ततः शिष्यो भगवान् मुनिर्विस्मयमाययौ तस्या शिष्यास्ततः सर्वे जगुः श्लोकमिदं पुनः मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः समाक्षरैश्चतुर्भिर्यः गीयतो महर्षिणा सोनो व्याहरणाद् भूयः शोकश्लोकत्वमागतः तस्य बुद्धिरियं जाता वाल्मीके भावितात्मनः कृत्स्नं रामायणं काव्यम् ईदृशैकरवाण्यहम् उदारवृत्तार्थपदैर्मनोरमैः ततः स रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनो यशस्करं काव्यमुदारधीर्मुनिः तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वं तदुपगतसमाससन्धियोगं मधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वम् ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे ब्रह्मागमनं नाम द्वितीयः सर्गः। ॐ तत्सत्।